ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಗುರುವಾರದ ಈ ದಿನ ನಾವು ನವನಾಥರ ಒಂದು ಅಪರೂಪದ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ದುಷ್ಟಶಕ್ತಿಗಳು ನಾಶವಾಗ್ತವೆ ಮತ್ತು ಎಂತಹದೇ ದೊಡ್ಡ ತೊಂದರೆ ಜೀವನದಲ್ಲಿದ್ರೂ ಅವುಗಳು ಪರಿಹಾರವಾಗ್ತವೆ, ದೀರ್ಘಾಯುಷ್ಯ ಲಭಿಸ್ತದೆ, ರೋಗ ನಾಶವಾಗ್ತದೆ ಮತ್ತು ಕಾರ್ಯಕ್ಷಮತೆ ಹೆಚ್ಚಾಗ್ತದೆ. ಮೊನ್ನೆ ಒಬ್ರು ನವನಾಥರ ಬಗ್ಗೆ ತಿಳಿಸಿಕೊಡ್ಲಿಕ್ಕೆ ಹೇಳಿದ್ರು, ಹಾಗಾಗಿ ಇವತ್ತು ನವನಾಥರ ಬಗ್ಗೆ ತಿಳ್ಕೊಳ್ವ. ನವನಾಥರ ಬಗ್ಗೆ ಮೂರು ಬೇರೆ ಬೇರೆ ಕಥೆಗಳು ಇವೆ. ಮೊದಲನೆಯ ಕಥೆಯ ಪ್ರಕಾರ ನವನಾಥರು ದತ್ತಾತ್ರೇಯ ಗುರುಗಳ ಶಿಷ್ಯರು. ಎರಡನೇ ಕಥೆಯ ಪ್ರಕಾರ ನವನಾಥ ಅಂದ್ರೆ ಶಿವದೇವರಿಗೆ ಸಂಬಂಧಿಸಿದ 9 ಮಂದಿರಗಳ ಸಮೂಹ. ಸ್ವತಃ ಮಹರ್ಷಿ ವಿಶ್ವಾಮಿತ್ರರೇ ಈ 9 ಮಂದಿರಗಳನ್ನು ಸ್ಥಾಪಿಸಿದ್ರು ಅನ್ನುವ ನಂಬಿಕೆ ಇದೆ. ಮೂರನೇ ಕಥೆಯ ಪ್ರಕಾರ ನವನಾಥರು ನಾರಾಯಣ ದೇವರ 9 ರೂಪಗಳು. ಈ 9 ರೂಪಗಳನ್ನು ಸ್ವತಃ ನಾರಾಯಣ ದೇವರೇ ಈ ಜಗತ್ತನ್ನು ನೋಡಿಕೊಳ್ಳುವುದಕ್ಕೋಸ್ಕರ ಉತ್ಪತ್ತಿಸಿದ್ದು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಪ್ರದೋಷ ಎಂದರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಪಾಪನಾಶ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶೋಭಾ ನಾಗರಾಜ್. ಶೋಭಾ ನಾಗರಾಜ್ ಅವರೇ ಸದಾ ಧರ್ಮದ ದಾರಿಯಲ್ಲಿ ನಡೆಯಿರಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ನವನಾಥರು ಯಾವ ಸಂಪ್ರದಾಯವನ್ನು ಆರಂಭಿಸಿದರು? ಎ, ರಾಜ ಸಂಪ್ರದಾಯ, ಬಿ, ಕಲ್ಪ ಸಂಪ್ರದಾಯ, ಸಿ, ಸಿದ್ಧ ಸಂಪ್ರದಾಯ, ಡಿ, ನಾಥ ಸಂಪ್ರದಾಯ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಅಪರೂಪದ ಶಕ್ತಿಶಾಲಿ ನವನಾಥ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ನವನಾಥ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ, ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ ಚೌರಂಗಿ ರೇವಾಣಕ ಭರ್ತಹರಿ ಸಂಜ್ಞಾಂ ಭೂಮ್ಯಾ ಬಭೂರ್ವ ನವನಾಥ ಸಿದ್ಧಾಃ. ಗೋರಕ್ಷ ಜಾಲಿಂಧರ ಚರ್ಪಟಾಶ್ಚ ಅಡಭಂಗ ಕಾನಿಫ ಮಚ್ಛಿಂದ್ರ ಆದ್ಯಾಹ. चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्वनवनाथसिद्धाः। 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 गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरी संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथ सिद्धाः। गोरक्षजालिन्धरचर्पटाश्च अडबङ्गकानिफमच्छिन्द्र आद्याः। चौरङ्गिरेवाणकभर्तहरि संज्ञां भूम्या बभूर्व नवनाथसिद्धाः। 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 ಧನ್ಯವಾದಗಳು.